ओम श्री गणेशाय नमः। श्री विष्णवे नमः। श्री विष्णुपञ्जरस्तोत्रम्। पुष्कर उवाच। त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत्। विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शार्ङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपे हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्मम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमेड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच। त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत्। विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शार्ङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपे हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा
ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्नम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमीड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत्। विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शार्ङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपे हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्नम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमीड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत्। विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शार्ङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपे हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः
कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्नम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमेड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत् विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शार्ङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपे हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्नम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमेड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत् विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शार्ङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपे हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां
डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्नम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमेड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत् विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शारङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपे हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत् सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्नम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमेड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत् विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शारङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे
ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपी हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्नम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमेड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत् विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शारङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपी हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्नम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमेड्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं
शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत्। विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शार्ङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपे हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्मम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमेज्यमीशानमनन्तमच्युतं जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्महरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। पुष्कर उवाच त्रिपुरं जघ्नुसः पूर्वं ब्रह्मणा विष्णुपञ्जरं शङ्करस्य द्विजश्रेष्ठ रक्षणाय निरूपितं वागीशेन च शक्रस्य बलं हन्तुं प्रयास्यतः तस्यं स्वरूपं वक्ष्यामि तत्त्वं शृणु जयादिमत्। विष्णुः प्राच्यां स्थितश्चक्रे हरिर्दक्षिणतो गदे प्रतीच्यां शार्ङ्गधृग्विष्णुर्जिष्णुः खड्गे ममोत्तरे ऋषिकेशोऽपि कोणेषु तच्छिद्रेषु जनार्दनः क्रोडरूपे हरिर्भूमौ नरसिंहोऽम्भरे मम क्रूरान्तममलं चक्रं भ्रमत्येतत्सुदर्शनम् अस्यांशुमाला दुष्प्रेक्षा हन्तु प्रेतनिशाचरान् गदा चेयं सहस्रार्चिः प्रदीप्ता पावकोज्ज्वला रक्षो भूतपिशाचानां डाकनीनां च नाशनी शारङ्गविस्फूर्जितं चैव वासुदेवस्य मद्रिपून् तिर्यग्मनुष्यकूष्माण्ड प्रेतादीन् हन्त्वशेषतः खड्गधारोज्ज्वलज्योत्स्ना निर्दूता ये समाहिताः ते यान्तु साम्यतां सद्यो गरुडेनेव पन्नगाः सर्वे भवन्तु ते सौम्याः कृष्णशङ्करवाहताः चित्तवृत्तिहरा ये मे जनाः स्मृतिहारकाः बलौजसाञ्च हर्तारश्चायाबिभ्रंशकाश्च ये केचोपभोगहर्तारो ये लक्षणनाशकाः कूसमाण्डे प्रणश्यन्तु विष्णुचक्रपराहताः बुद्धिस्वास्थ्यं मनः स्वास्थ्यं स्वास्थ्यमैन्द्रियकं यथा ममास्तु देवदेवस्य वासुदेवस्य कीर्तनात् पृष्ठे पुरस्तान्मम दक्षिणोत्तरे विकोणतश्चास्तु जनार्दनो हरिः तमेज्यमीशानमनन्तमच्युतं
जनार्दनं प्रणिपतितो न सीदति यथा परं ब्रह्म हरिस्तथा परो जगत्स्वरूपश्च स एव केशवः सत्येन तेनाच्युतनामकीर्तनात् प्रणाशयेत्तु त्रिविधं ममाशुभम्। अग्निपुराणांतर्गतम श्री विष्णुपंजरम स्तोत्रम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। हर हर महादेव।